अथ पातञ्जलयोगसूत्रपाठः। पातञ्जलयोगसूत्रपाठः। अथ समाधिपादः। अथ समाधिपादः। अथ योगानुशासनम्। अथ योगानुशासनम्। योगानुशासनम्। अथ योगानुशासनम्। अथ योगानुशासनम्। योगश्चित्तवृत्तिनिरोधः। योगः चित्तवृत्तिनिरोधः। चित्तवृत्तिनिरोधः। योगश्चित्तवृत्तिनिरोधः। योगश्चित्तवृत्तिनिरोधः। तदा द्रष्टुस्वरूपेऽवस्थानम्। तदा द्रष्टुः स्वरूपेऽवस्थानम्। स्वरूपेऽवस्थानम्। तदा द्रष्टुस्वरूपेऽवस्थानम्। तदा द्रष्टुस्वरूपेऽवस्थानम्। वृत्तिसारूप्यमितरत्र। वृत्तिसारूप्यम् इतरत्र। वृत्तिसारूप्यमितरत्र। वृत्तयः पञ्चतयः क्लिष्टाः। वृत्तयः पञ्चतयः क्लिष्टाः। वृत्तयः पञ्चतयः क्लिष्टाः। वृत्तयः पञ्चतयः क्लिष्टाः। प्रमाणविपर्ययविकल्पनिद्रास्मृतयः। प्रमाणविपर्यय विकल्पनिद्रास्मृतयः। प्रमाणविपर्यय विकल्पनिद्रास्मृतयः। प्रत्यक्षानुमानागमाः प्रमाणानि। प्रत्यक्ष अनुमानागमाः प्रमाणानि। प्रत्यक्षानुमानागमाः प्रमाणानि। विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम्। विपर्ययः मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम्। विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम्। शब्दज्ञानानुपाते वस्तुशून्यो विकल्पः। शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। शब्दज्ञानानुपाते वस्तुशून्यो विकल्पः। शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः।
अभावप्रत्ययालम्बनावृत्तिर्निद्रा अभाव अभाव प्रत्ययालम्बना प्रत्ययालम्बना वृत्तिर्निद्रा वृत्तिर्निद्रा अभावप्रत्ययालम्बना वृत्तिर्निद्रा अभावप्रत्ययालम्बना वृत्तिर्निद्रा अनुभूत विषया सम्प्रमोष स्मृतिः अनुभूत विषया सम्प्रमोषः विषया सम्प्रमोषः स्मृतिः अनुभूत विषया सम्प्रमोष स्मृतिः अनुभूत विषया सम्प्रमोष स्मृतिः अभ्यासवैराग्याभ्याम् तन्निरोधः अभ्यासवैराग्याभ्याम् तन्निरोधः अभ्यासवैराग्याभ्याम् तन्निरोधः अभ्यासवैराग्याभ्याम् तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः तत्र स्थितौ यत्नोऽभ्यासः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः स तु दीर्घकाल नैरन्तर्य सत्कारासेवितो दृढभूमिः स तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् दृष्टानुश्रविक विषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परम् पुरुषख्यातेर्गुणवैतृष्ण्यम् तत्परम् पुरुषख्यातेः गुणवैतृष्ण्यम् तत्परम् पुरुषख्याते गुणवैतृष्ण्यम् वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः वितर्कविचार आनन्दास्मितारूपानुगमात्
सम्प्रज्ञातः सम्प्रज्ञातः वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः विरामप्रत्ययाभ्यासपूर्वः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः संस्कारशेषोऽन्यः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानाम् भवप्रत्ययः भवप्रत्ययः विदेहप्रकृतिलयानाम् विदेहप्रकृतिलयानाम् भवप्रत्ययो विदेहप्रकृतिलयानाम् भवप्रत्ययो विदेहप्रकृतिलयानाम् श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषाम् श्रद्धावीर्य स्मृतिसमाधि प्रज्ञापूर्वक इतरेषाम् प्रज्ञापूर्वक इतरेषाम् श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषाम् श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषाम् तीव्रसंवेगानामासन्नः तीव्रसंवेगानाम् आसन्नः तीव्रसंवेगानामासन्नः मृदुमध्याधिमात्रत्वात्ततोऽपि विशेषः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा प्रणिधानाद्वा ईश्वरप्रणिधानाद्वा क्लेशकर्म विपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः क्लेशकर्म विपाकाशयैः अपरामृष्टः पुरुषविशेष ईश्वरः क्लेशकर्म विपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः
क्लेशकर्म विपाकाशयैरपरामृष्टपुरुषविशेष ईश्वरः तत्र निरतिशयम् सर्वज्ञबीजम् तत्र निरतिशयम् सर्वज्ञबीजम् तत्र निरतिशयम् सर्वज्ञबीजम् स एष पूर्वेषामपि गुरुः कालेनानवच्छेदात् स एषः पूर्वेषामपि गुरुः कालेनानवच्छेदात् स एष पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तस्य वाचकः प्रणवः तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् तज्जपः तदर्थभावनम् ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च ततः प्रत्यक्चेतनाधिगमोऽपि अन्तरायाभावश्च ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च व्याधिस्त्यानसंशयप्रमादालस्याविरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः व्याधिस्त्यानसंशय प्रमादालस्याविरति भ्रान्तिदर्शन अलब्धभूमिकत्व अनवस्थितत्वानि चित्तविक्षेपाः तेऽन्तरायाः व्याधिस्त्यानसंशयप्रमादालस्याविरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः व्याधिस्त्यानसंशयप्रमादालस्याविरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासाविक्षेपसः भुवः दुःखदौर्मनस्य अङ्गमे जयत्व श्वासप्रश्वासाः विक्षेपसः भुवः
दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासाविक्षेपसः भुवः दुःखदौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासाविक्षेपसः भुवः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः तत्प्रतिषेधार्थम् एकतत्त्वाभ्यासः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्री करुणामुदितोपेक्षाणाम् सुखदुःखपुण्यापुण्यविषयाणाम् भावनातश्चित्तप्रसादनम् मैत्री करुणा मुदितोपेक्षाणाम् सुखदुःख पुण्यापुण्यविषयाणाम् भावनातश्चित्तप्रसादनम् मैत्री करुणामुदितोपेक्षाणाम् सुखदुःखपुण्यापुण्यविषयाणाम् भावनातश्चित्तप्रसादनम् मैत्री करुणामुदितोपेक्षाणाम् सुखदुःखपुण्यापुण्यविषयाणाम् भावनातश्चित्तप्रसादनम् प्रच्छर्दनविधारणाभ्याम् वा प्राणस्य विधारणाभ्याम् वा प्राणस्य प्रच्छर्दनविधारणाभ्याम् वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धनी विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धनी विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धनी विशोका वा ज्योतिष्मती विशोका वा ज्योतिष्मती विशोका वा ज्योतिष्मती वीतरागविषयम् वा चित्तम् वीतरागविषयम् वा चित्तम् वीतरागविषयम् वा चित्तम् स्वप्ननिद्राज्ञानालम्बनम् वा ज्ञानालम्बनम् वा स्वप्ननिद्राज्ञानालम्बनम् वा यथाभिमतध्यानाद्वा ध्यानाद्वा यथाभिमतध्यानाद्वा
परमाणुपरममहत्त्वान्तोऽस्य वशीकारः परमाणु परममहत्त्वान्तोऽस्य वशीकारः परमाणुपरममहत्त्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तत्स्थतदञ्जनता समापत्तिः क्षीणवृत्तेः अभिजातस्येव मणेः गृहीतृग्रहणग्राह्येषु तत्स्थ तदञ्जनता समापत्तिः क्षीणवृत्तेरभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तत्स्थ तदञ्जनता समापत्तिः क्षीणवृत्तेरभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तत्स्थतदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का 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 समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्भासा निर्वितर्का स्मृतिपरिशुद्धौ स्वरूपशून्येव अर्थमात्रनिर्भासा निर्वितर्का स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्भासा निर्वितर्का स्मृतिपरिशुद्धो स्वरूपशून्येवार्थमात्रनिर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता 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 सूक्ष्मविषयत्वम् चालिङ्गपर्यवसानम् सूक्ष्मविषयत्वम् च अलिङ्गपर्यवसानम् सूक्ष्मविषयत्वम् चालिङ्गपर्यवसानम् ता एव स बीजः समाधिः ता एव
ता एव सबीजः समाधिः सबीजः समाधिः ता एव सबीजः समाधिः ता एव सबीजः समाधिः निर्विचारवैशारद्येऽध्यात्मप्रसादः निर्विचारवैशारद्ये अध्यात्मप्रसादः अध्यात्मप्रसादः निर्विचारवैशारद्येऽध्यात्मप्रसादः निर्विचारवैशारद्येऽध्यात्मप्रसादः ऋतम्भरा तत्र प्रज्ञा ऋतम्भरा ऋतम्भरा तत्र प्रज्ञा तत्र प्रज्ञा ऋतम्भरा तत्र प्रज्ञा ऋतम्भरा तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् श्रुतानुमान प्रज्ञाभ्याम् अन्यविषया विशेषार्थत्वात् श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् तज्जः संस्कारोऽन्यसंस्कारप्रतिबन्धी तज्जः संस्कारः अन्यसंस्कारप्रतिबन्धी तज्जः संस्कारोऽन्यसंस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधान्निर्बीजः समाधिः तस्यापि निरोधे सर्वनिरोधात् निर्बीजः समाधिः तस्यापि निरोधे सर्वनिरोधान्निर्बीजः समाधिः इति समाधिपादः